నా పేరు హాస్యప్రియ. మా నాన్న పేరు కళ్యాణరామ్. మా అమ్మ పేరు కృష్ణవల్లి. నేను థర్డ్ క్లాస్ చదువుతున్నాను. నేను నేను ఫిఫ్త్ చాప్టర్ చెప్పబోతున్నాను. ఓం శ్రీ పరమాత్మనే నమః. అద పంచమోధ్యాయ పురుషోత్తమ ప్రాప్తి యోగ. పేరు చాప్టర్ ఫిఫ్త్ మళ్ళీ మ్యామ్. అథ పంచమోధ్యాయः కర్మ సన్యాస యోగः. अथ पंचमोऽध्यायः कर्मसन्न्यासयोगः। अर्जुन उवाच सन्न्यासं कर्मणां कृष्ण पुनर्योगं च शंससि यच्छ्रेयेतयोरेकं धर्मे ब्रूहि सुनिश्चितं। श्रीभगवानुवाच सन्न्यासः कर्मयोगश्च निःश्रेयसकरा उभौ तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते। ज्ञेयः स नित्यसन्न्यासी योगद्वेष्टि न काङ्क्षति विद्वन्द्वो हि महाबाहो सुखं बन्धात् प्रवृच्यते। साङ्ख्ययोगो पृथक् भावाः प्रवदन्ति न पण्डिताः एकमप्यास्ति सम्यक् उपयो विन्दते फलं यः साङ्ख्यैः प्राप्यते स्थानं तद्योगैरपि गम्यते। एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति समं पश्यन् हि सर्वत्र सममस्ति మళ్ళీ तमेश्वरम्। పశ్యతి స పశ్యతి మళ్ళీ ఒకసారి చెప్పు. సన్యాసస్తు सन्न्यासस्तु महाबाहो दुःखमाप्तुमयो गतः योगयुक्तो मुनिर्ब्रह्म न चिरेणाधिगच्छति। योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मा भूतात्मा कुर्वन्नपि न लिप्यते। नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्वविद् पश्यन् शृण्वन् स्पृशन् जिघ्रन् अश्नन् गच्छन् स्वपन् श्वसन् प्रलवन् विसृजन् गृह्णन् उन्मिषन्निमिषन्नपि इन्द्रियाणि इन्द्रियार्थेषु वर्तन्ते तथारयन् ब्रह्मण्याथाय कर्माणि सङ्गं त्यक्त्वा फलानि च సంగం త్యక్వా कर्तव्यानीति मे। తప్పు చెప్పు మళ్ళీ చెప్పు. సంగం త్యక్వా కరోతి యః. सङ्गं त्यक्त्वा करोति यः लिप्यते न स पापेभ्यः पद्मपत्रमिवाम्भसा कार्येण मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति। सङ्गं त्यक्त्वात्मशुद्धये युक्तः कर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम् अयुक्तः कामकारेण फले सक्तो निबध्यते सर्वकर्माणि मनसा सन्न्यस्यास्थेषु कम्बसि नवद्वारे पुरे देहि नैव कुर्वन्न कारयन् न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते नादत्ते कस्यचित् पापं न चैव सुकृतं विभुः अज्ञानेनावृतं ज्ञानं अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः ज्ञानेन तु तदज्ञानं येषामासितमात्मनः तेषामादित्यवत् ज्ञानं प्रकाशयति तत्परं तद्बुद्धयस्तदात्मानः तन्निष्ठास्तत्परायणाः गच्छन्त्य पुनरावृत्तिं ज्ञाननिधूतकल्मषाः विद्याविनयसम्पन्ने ब्राह्मणैकविहस्तिनि शुनि चैव स्वपाके च पण्डिताः समदर्शिनः इहैव तेऽर्जितः सर्गः येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थिताः न प्रहृष्येत् प्रियं प्राप्य नोद्विजेत् प्राप्य च प्रियं स्थिरबुद्धिरसम्मूढः ब्रह्मविद् ब्रह्मणि स्थितः बाह्यस्पर्शेष्वसक्तात्मा विन्दत्यात्मनि यत्सुखं स ब्रह्मयोगयुक्तात्मा सुखमक्षयमश्नुते एहि संस्पर्शजा भोगाः दुःखयोनय एव ते आद्यन्तवन्तः कौन्तेय न तेषु रमते बुधः शक्नोति हैव यः सोढुं प्राक्शरीरविमोक्षणात् कामक्रोधोद्भवं वेगं तयुक्तः स सुखी नरः योऽन्तः सुखोऽन्तरारामः तथा तज्ज्योतिरेव यः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्मनिर्वाणं विषयक्षीणकल्मषाः छिन्नद्वैतायतात्मानः
सर्वभूतहिते रताः कामक्रोधवियुक्तानां यतीनां यतचेतसाम् अवितो ब्रह्मनिर्वाणं वर्तते विदितात्मनां स्पर्शान् कृत्वा बहिर्बाह्या चक्षुष्टैवान्तरे भ्रुवोः प्राणापानौ समौ कृत्वा आसाभ्यन्तरचारिणं यतेन्द्रियमनोबुद्धिः मुनिर्मोक्षपरायणः विगतेच्छाभयक्रोधः यः सदा मुक्त एव सः भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मसन्न्यासयोगो नाम पञ्चमोऽध्यायः। జై గురుదత్తనా. మెమరీ మర్చిపోతున్నావు కదా అక్కడక్కడ శ్లోకాస్. కొంచెం మెమరీ జాగ్రత్తగా ప్రాక్టీస్ అయ్యి ఇంకొక 2 టైమ్స్ 3 టైమ్స్. ఇక్కడ చూడు నాన్న 17 శ్లోకాలు. తద్బుద్ధయస్తదాత్మాన తన్నిష్టాస్తత్పరాయణా. ఫస్ట్ పరాయణ అని చెప్పు, తర్వాత పరాయణ అని చెప్పు మళ్ళీ. ఓకేనా? నెక్స్ట్ అలాగే 10th శ్లోకాలో చూడు. బ్రహ్మణ్యాధాయ కర్మాణి సంగం త్యక్త్వా కరోతి యః లిప్యతే న స పాపేన. అక్కడ ఏదో పాపేభ్యః అని ఏదో చెప్పినట్టున్నావు, పాపేనాకి. ఓకేనా? పద్మపత్రమివాంభస. జయగురుదత్త మెమరీ మాత్రం ఇంకొక 2 2 టైమ్స్ 3 టైమ్స్ ప్రాక్టీస్ చెయ్యి జాగ్రత్తగా. మహాప్రాణాలు కూడా అలాగే. ఓకేనా? ఓకే జయగురుదత్త. ఓకే.